विश्वावसुनाम संवत्सरे उत्तरायणे फाल्गुनमासे शुक्लपक्षे अष्टम्यां तिथौ वासरः सौम्यवासरे शुभनक्षत्रे शुभयोगे शुभकरणे मङ्गलविशेष विशिष्टायां शुभतिथौ कुम्भालगोत्रोद्भवस्य जगन्मोहन रेड्डी नामधेयस्य भारती नामधेयायाः आयुष्याभिवृद्ध्यर्थं सहकुटुम्बस्य आयुष्याभिवृद्ध्यर्थं लोककल्याणार्थं प्रजा परिपालना सिद्ध्यर्थं अस्मिन् लोके यथा न्याय परिपालना सिद्ध्यर्थं अस्मिन् देशे क्षामणांबर महामारी प्रवेशाग्नि भयकार चोरादि सकल भय निवारणार्थं आगमिष्यमान द्विसहस्राधिक एकोनत्रिंशत् शीघ्रकाल राष्ट्र मुख्यमंत्री पदवी योग्यता सिद्ध्यर्थं देश परिपालना सिद्ध्यर्थं अस्य राष्ट्रस्य प्रजाहितानां सुपरिपालना सिद्ध्यर्थं अस्मिन् प्रतिष्ठा महोत्सवाङ्गत्वेन भवति सदाशु पुरुषस्वेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते। अस्य यजमानस्य शीघ्रकाल द्विसहस्र एकोनत्रिंशत् वत्सरे राष्ट्र मुख्यमंत्री पदवी योग्यता सिद्धिपूर्वक सुधर्म परिपालन योग्यता सिद्धिर्भवन्त श्रीमन्तो महान्तो न गृह्णन्तु। तथास्तु। सर्वत्र राजद्वारे राजमुखे सर्वत्र दिग्विजया सिद्धिर्भवन्त श्रीमन्तो महान्तो न गृह्णन्तु। तथास्तु। सत्याः यजमानस्य कामाः। रोचमानः शोभनश्च भवानः कल्याणः। अभिरेवैनं देवताभिरुद्धरति। यावदेवै देवतास्ताः सर्वा वेदविद्ब्राह्मणे वसन्ति। तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यान्न श्रीरङ्गीर्तये देता एव देवताः प्रीणाति। पर्याप्त्यानन्दरायाय सर्वस्तोमोदिरात्रवत्तममहद्भवति सर्वस्याप्ते सर्वस्य नित्ये सर्वमेव तेनाप्नोति सर्वं जयति। एव शरदो वर्धमान इत्यपि निगमो भवति शतमिति शतं दीर्घमाय मरुत एनावर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः। ओषधयः सगुंसवोषधयः संवदन्ते वदन्ते सगुं संवदन्ते वदन्ते सोमेन सोमेन वदन्ते वदन्ते सोमेन सोमेन सह सह सोमेन सोमेन सह सह राज्ञा राज्ञा सह सह राज्ञा राज्ञेति राज्ञा यस्मै करोति करोति यस्मै यस्मै करोति करोति ब्राह्मणो ब्राह्मणः करोति करोति ब्राह्मणः ब्राह्मणस्तं ब्राह्मणो ब्राह्मणस्तं तगुं राजन् राजन् तगुं तगुं राजन् राजन् पारयामसि पारयामसि राजन् राजन् पारयामसि पारयामसीति पारयामसि। ఉన్నట్టుంది। హర మహాదేవ శంభో శంకర. జనసంద్రంతో జగన్నాథుడి ఆ జగన్మోహనుడి సంద్రంతో అన్నట్టుగా ఈరోజు అభిమానులు భక్తాదులు పోటెత్తారు. వేలాదిగా దాదాపు ఒక 20,000 మంది పైచీలకు భక్తాదులు అభిమానులు ఈ ప్రాంతానికి రావటం, మారు మ్రోగిపోవటం, నభూతో న భవిష్యతి అనే విధంగా జరిగిన ఈ కార్యక్రమం కన్నుల పండుగగా జరిగింది. హర హర మహాదేవ శంభో శంకర అనుకున్నాము, అనుకున్నది అయ్యింది. రావాలనుకున్న వారు రానే వచ్చారు. జగన్మోహన్ రెడ్డి గారి హలో హలో జగన్మోహన్ రెడ్డి గారి రాక కోసం వేలాదిగా ఎదురు చూసిన అభిమానులు, ఆలయ నందీశ్వరాలయ వేడుకకు విచ్చేసిన భక్తాదులు ఏకమై దాదాపు 20